Bhagavad Gita Chapter 4 Text 38. नहि नहि ज्ञानेन ज्ञानेन सदृशं सदृशं नहि ज्ञानेन सदृशं नहि ज्ञानेन सदृशं नहि ज्ञानेन सदृशं पवित्रं पवित्रम् इह इह पवित्रम् इह पवित्रम् इह विद्यते विद्यते पवित्रम् इह विद्यते पवित्रम् इह विद्यते पवित्रम् इह विद्यते। न हि ज्ञानेन सदृशं पवित्रम् इह विद्यते न हि ज्ञानेन सदृशं पवित्रम् इह विद्यते न हि ज्ञानेन सदृशं पवित्रम् इह विद्यते न हि ज्ञानेन सदृशं पवित्रम् इह विद्यते। तत् तत् स्वयं स्वयं तत्स्वयं तत्स्वयं योग योग संसिद्ध संसिद्ध योग संसिद्ध योग संसिद्ध योग संसिद्ध तत्स्वयं योग संसिद्ध तत्स्वयं योग संसिद्ध तत्स्वयं योग संसिद्ध। कालेनात्मनि कालेनात्मनि विन्दति विन्दति कालेनात्मनि विन्दति कालेनात्मनि विन्दति कालेनात्मनि विन्दति। तत्स्वयं योग संसिद्ध कालेनात्मनि विन्दति तत्स्वयं योग संसिद्ध कालेनात्मनि विन्दति तत्स्वयं योग संसिद्ध कालेनात्मनि विन्दति। न हि ज्ञानेन सदृशं पवित्रम् इह विद्यते तत्स्वयं योग संसिद्ध कालेनात्मनि विन्दति न हि ज्ञानेन सदृशं पवित्रम् इह विद्यते तत्स्वयं योग संसिद्ध कालेनात्मनि विन्दति न हि ज्ञानेन सदृशं पवित्रम् इह विद्यते तत्स्वयं योग संसिद्ध कालेनात्मनि विन्दति। हरे कृष्ण।